ो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो, शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वमेव प्रत्यक्षम् ब्रह्म उपदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः ॐ सहना भवतु सहनो पुनत्तु सह वीर्यङ्करवाहि

कथ्यन्ते शिष्यस्य अनुप्रश्नाः आरब्धाः उत अविद्वान् अमुं लोकं प्रेत्य कश्चन गच्छति इति प्रश्नः गच्छति न वा इति तत्र प्रश्नद्वयं भवति तथा च अविद्वद्विषयकप्रश्नद्वयं विद्वद्विषयकप्रश्नद्वयम् इति स्वीकृत्य अथ अनुप्रश्नाः इत्यत्र विद्यमान

अतः इदानीं विद्वद्विषयकसंशयः अपि भवति विदुषां विषयकसंशयः अपि भवति कथं ब्रह्मविदाप्नोति परम् इति पूर्वमुक्तं ब्रह्मविद् नाम यः ब्रह्म वेत्ति इत्युक्ते विद्वान् इत्यर्थः तस्यापि ब्रह्मविदुषः अपि यः ब्रह्मवेत्ति तस्यापि ब्रह्मप्राप्तिः इदानीम् आशङ्क्यते समानञ्चेदपि ब्रह्म

తన్ వర్తా ప్రశ్న ప్రశ్న ఆహో విద్వాన్ పురుథ తద్విషయక ప్రశ్న విద్వద్విషయక ప్రశ్న కమితి విద్వ విద్వన్ బ్రహ్మవి క్షిద్ ప్రీత అముం లోకం సమశ్ను ప్రనోతి సమష్ను ఉంది

अतः तं प्रति प्रश्नः आहो विद्वान् इति क्वर्थः विद्वन् ब्रह्मविदपि नाम यः विद्वान् वर्तते सः ब्रह्मविदपि ब्रह्म जानाति चेदपि कश्चिदितः प्रेत्य आहो विद्वान् अमुं लोकं प्रेत्य प्रेत्य इत्यस्य प्रकृष्टतया इतः यः प्रेतः इत्युच्यते प्रेतः नाम मरणानन्तरम् इतः प्रेत्य इतः मरणं प्राप्य अमुं लोकं

समश्नुते उ इत्येवं स्थिते अयादेशे तत्र काचित् प्रक्रिया अत्र वर्तते विशिष्टा विलक्षणा च प्रक्रिया किमित्युक्ते आहो इति आदौ वर्तते अनन्तरं समश्नुते समश्नुता उ इत्यस्ति प्रथमं तावत् समश्नुता उ इत्यत्र कृतप्रयोगो वर्तते किन्तु तद्रूपं कथं भवति इति भाष्यकाराः वदन्ति

యకారస్య ఉోప అనంతరం అకారస్య అకార్య అకారాష్ణుత సమష్ణుత యకారస్య లోపే సతి అకారామ సమష్ జాతం త్లుత సమష్ణుత జాతం వైదిక ప్రక్రియ అనంతరం ప్లూతి సమష్ణుత वक्ष्यण तद जात सुता उ तथम उकार उुकार वक्ष्यण अधस्तादकर्ष्य अर्था तकारं पूर्वस्माशब्द्यासज्य त्रपकर्षण व्यास व्यासक्ति तथा व्यासज्य क्या किसज्य है पूर्व पूर्वस्मिन् प्रश्ने उत इत्यस्ति उत इत्युक्ते किं वा इति प्रश्न तथा च अत्र प्रश्नार्थकः स उत इति पूर्वतनप्रश्ने प्रथमप्रश्ने उत अविद्वान् अमुं लोकं प्रेत्य इत्यत्र उत शब्दः यः वर्तते तस्मात् तकारः व्यासज्यते कुत्र अत्र अत्र उ इत्यस्ति तकारः नास्ति पूर्वतनप्रश्नात् तकारस्य व्यासज्जनम् अनन्तरम्

ततः प्राक आहो इत्यस्मात् प्राक् अर्थात् उत आहो इति जातम् उत आहो इत्यत्र उता, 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 उताहो इति भवति उताहो इति जातम् इदानीं तथा च कथम् अन्वयः उताहो विद्वान् अमुं लोकं प्रेत्य कश्चित् समश्नुते इति प्रश्नः अवगतम् वा पश्यन्तु पुनः विद्वद्विषयकप्रश्नः कथमारब्धः आहो विद्वानमुं लोकं प्रेत्य

ఎకారే లుప్తే సతి కం అవశిష్టం సమష్ణుత జాతం తకార్తి సమష్ణుత జాత అన్వయ్ వస్తు నశ అత్యం పూర్వతన మంత్రే ఉత ఉద్వానుకం ప్రేత మంత్రే తకారో ఉత ఇది శబ్దో వర్త వ్యాస్యం तकार व्यासज्य उत इति कृत्वा तत्पदम् आदौ योजयित्वा आदौ नाम अस्य मन्त्रस्य आदो आहो इति अस्ति आहो इति पदात् प्राक् संस्थाप्य उत आहो इति जातम् इदानीं सवर्णदीर्घे कृते सति उताहो तथा च उताहो इत्यस्य कोऽर्थ किं वा इत्यर्थः अन्यः विकल्पः उताहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुते इति अन्वयः कर्तव्यः अत्र संशयो अस्ति वा इति तत्र अन्वयः प्रदर्शितः समश्नुते प्राप्नोति समश्नुते उ इत्येवं स्थिते अयादेशे यलोपे च कृते अकारस्य प्लुतिः समश्नुता उ इति उकारञ्च वक्ष्यमाणम् अधस्तादकृष्य तकारञ्च पूर्वस्मादुतशब्दात् व्यासज्य आहो इत्येतस्मात् पूर्वम् उतशब्दं संयोज्य పృచ్చతే ఉతాహో వివా ఇదాని ప్రశ్న కథం జాతం జాత ఉతాహో వివాన్ అముం లోకం ప్రశ్త్ సమష్ణుతే వివాన్ సమష్ణుతే అముంకం ఇదం రూపం జాతం ప్రదర్శయ విద్వాన్ అముం లోకం సమష్ణుతే సమష్ణుతే పక్షద్వం జావా అవిద్వాన్ ఇవ

न इत्यनेन प्रश्नद्वयं सम्पाद्य विद्वद्विषयकप्रश्नद्वयम् अविद्वद्विषयकप्रश्नद्वयम् स्वीकृत्य प्रश्न प्रश्नस्य चतुष्टयत्वं सम्पाद्य बहुवचनस्य व्यवस्था कृता अनुप्रश्नाः इत्यत्र विद्यमान बहुवचनस्य इदानीं प्रश्नद्वयं वा भवितुमर्हति प्रश्नद्वयमेव इति स्वीकृत्यापि सङ्गमयितुं शक्यते योजयितुं शक्यते इति भाष्यकाराः वदन्ति कथं किंवा यथा अविद्वानी वा विद्वान पे ना समझने ते इत्यापराप प्रश्न द्वावेव वा प्रश्नो विद्वत अविद्वत द्विशायवु प्रश्न द्रायमीय वा आत्रा शक्य ते कथम बहुचनन्तु सामर्थ्य प्राप्त प्रश्नान घटते अर्थाविद्वत द्विशाय कहा ये कहा प्रश्न हां

तरही इदानीम अस्मिन पक्षे खास समस्या अनुप्रस्थना हाय तत्र बहुवचनन कथम प्रश्नानाम बहुत तम विवक्षित्वा कलु तत्र बहुवचनन कथम तरही तत्र बहुवचनस्या कथम व्यवस्था तदानी मुच्छते बहुवचनं तु सामर्थ्य प्राप्त प्रश्नान्तर अपेक्षया घटते सामर्थ्य प्राप्त इत्युते

अस्ति ब्रह्मेति चेद्वेद इत्यस्ति तथा च किं जातम् तत्र एकविषयक समानविषयकोटि नाम कोटिद्वय उपस्थापकवाक्यद्वयं जातम् असद्ब्रह्मे इति वेदचेत् अस्ति ब्रह्मे इति वेदचेत् इति श्रवणात् अस्ति नास्ति इति संशयः तर्हि इदानीम् अस् ब्रह्म अस्ति न वा इति एकः संशयः एकः प्रश्नः तर्हि इदानीं किं जातं प्रश्नत्रयं जातं ब्रह्मणः

अस्ति ब्रह्मे चेद्वेद इत्यनेन इति श्रवणात् अस्ति नास्ति इति संशयः ब्रह्मणः सत्त्व असत्त्वविषयकसंशयः ततः अर्थप्राप्तः किमस्ति नास्ति इति प्रथमो अनुप्रश्नः यत् सामर्थ्यात् प्राप्यते इत्यस्य कोऽर्थः ब्रह्म ब्रह्म अस्ति चेत् इत्यस्य कोऽर्थः ब्रह्म अस्ति न वा इति संशयः अस्ति इत्येव अर्थः अतः संशय संशयः संशयसामर्थ्यादेव अस्य प्रश्नत्वं घटते कथं प्रश्नः ब्रह्म अस्ति नास्ति ब्रह्म अस्ति वा नास्ति वा इति प्रश्नः तदेव प्रथमः प्रश्नः भवितुमर्हति ब्रह्मणः अपक्षपातित्वात् अविद्वान् गच्छति न गच्छति इति द्वितीयः प्रश्नः भाष्यकारः स्वयमेव इदानीं प्रश्नस्य बहुत्वं कथं सम्पादयितुं शक्यते इति साक्षात् ते प्रदर्शयन्ति प्रथमः प्रश्नः कः

అత తృతీయ ప్రశ్న కిం విద్వాన్ సమష్ణు నమష్ణుతే తృతీయ అను ప్రశ్న తదనీ విద్వాన్ ప్రనోతి నమష్ణుతే నా ప్రాప్నోతి బ్రహ్మ ప్రతి తృతీయ ప్రశ్న ఏతేషాం ప్రతివచనాథం ఉత్తరగ్రంథ ఆరే అర్థ ఇద ప్రశ్నత్ర జాతం బ్రహ్మ అస్తి విద్వాన్ అవిద్వాన్ బ్రహ్మ ప్రాప్ోతి న విద్వాన్ బ్రహ్మ ప్రాప్నోతి నవ ఇది ప్రశ్నత్ర ఎం అను ప్రశ్నానా ఉత్తరార్థమే అగ్రిమ భాగ ఉత్తరగ్రంథ ఆరభ్యే తస్తి తావ్య ప్రథమ ప్రశ్న బ్రహ్మ అస్తి నవ ఇది తరి ప్రథమం అస్తిత్వం ప్రథమం తన్న ఉన్న ఉ సత్యం జ్ఞానమనంతం బ్రహ్మ ఇది

ప్రథమం తావత్ బ్రహ్మణ సత్యం ఉచ్యత సత్యం జ్ఞానవనంతం బ్రహ్మతి తథం సత్యం ఇేతద్దు వ్యం ఇదముచ్యత సత్యం జ్ఞానవంతం బ్రహ్మతి బ్రహ్మణ తత్ కథమితి నోక్తం అతితి వ్యం కృతు అగ్రెవక్త సత్యముచ్య బ్రమణ సత్యవోక్ సత్వోక్త్యా బ్రహ్మ సత్ సత్యం జ్ఞానమనంతం బ్రహ్మ బ్రహ్మణ సత్యముచ్యం హి సదే సత్యం సదే సత్యం అర్థాగత్రత్తవ్యే బ్రహ్మ సత్యం ఖలు త్రమతి ప్రశ్న తరం కథ ముచ్యత్యం సత్యం నామరముచ్య

सत्यशब्दस्य सत्वमित्येव अर्थः अतः ब्रह्म सत, सत् सद्रूपम् इति तत्र व्याख्यानं कृतम् अतः इदानीं सत्वं सत्यत्वम् अनयोः कोऽपि भेदो नास्ति उक्तं मि सदेव सत्यमिति सदेव सत्यं स यत् सत् तदेव सत्यम् अतः कोऽपि भेदो नास्ति इति कृत्वा संशयः न कर्तव्यः तस्मात् सत्त्वोक्त्या एव सत्यत्वमुच्यते सत् ಶ ತಂ ಬ್ರಹ್ಮಣ ಉಚ್ಯತೆ ಉಭಯರ ಸನವಿಷಯಕ ಅರ್ಥತ ಅವಗಮ್ಯತೆ ಅಂಥ ಶಬ್ದನುಗಮ್ ಅನಿವಿ ಅರ್ಥ ಅನ್ವಿಕರ್ಥವ್ಯತೆ ಅಥ್ಞತೆ ಅಂಥ ಶಬ್ದನುಗಮ್ ಅನೇಕ ಅಬ್ಬ ಅಂಥ ಶಬ್ದನುಗಮ್ तेषां ते शब्द ज्ञायते तैरव शब्द शब्दस्वास्थ इद्ये शब त्रंथस शब्दनुग्मा अनि अर्थन अन्वता उत्तराणी वाक्या अर्थात अन अर्थन सत्यमें सदे सत्यं अर्थन अन्वता अग्रिमा सर्वाण्यप उत्तरा वाक्या तत्मचते यदेश यदेव आकाश यदेषाकाश आनन्दो न स्यात् सर्वत्रापि अस्मिन्नेव अर्थे नाम सत्यत्वं सत्त्वम् उभयमपि समानम् इति दृष्ट्या एव अग्रिमग्रन्थः वर्तते इत्यतः तेनैव ज्ञायते तादृशशब्दस्वारः स्यादेव वाक्यस्वारस्यादेव अर्थस्वारस्यादेव अत्र भेनो नास्ति इति ज्ञायते तथा च ब्रह्म

तद्विशेषतो गृह्यते यथा घटादि व्याप्तिं प्रदर्शयति पूर्वपक्षी यद्यद् वर्तते तद्विशेषतो गृह्यते यथा घटादि घटादिकं विशेषतो गृह्यते यतः घटः वर्तते यदि वर्तते तर्हि अवश्यमेव विशेषतः गृह्यते एवं खलु ज्ञानविषयो भवति विशेषेण यन्नास्ति तन्नोपलभ्यते यथा शशविषाणादि उभयोपि अस्ति यदस्ति तद्विशेषतो गृह्यते यन्नास्ति तद्विशेषतः नोपलभ्यते यथा शशविषाणादि तथा नोपलभ्यते ब्रह्म तथा च ब्रह्म नोपलभ्यते अतः ब्रह्म नास्ति इति आवत् तथा च विशेषेण अगृह्यमाणत्वात् ब्रह्मणः असत्त्वम् अत्र आशङ्क्यते तस्मात् विशेषतः अग्रहणात् नास्ति इति तथा च ब्रह्मविशेषतः नाम तत्र गुणवत्वेन वा क्रियावत्वेन वा ब्रह्मणि ब्रह्मणः ग्रहणं नास्ति अतः विशेष विश नाम विशिष्टतया ब्रह्मणः ज्ञानं नास्ति कस्यापि विशेषतया ग्रहणं तस्य न भवति इदं तया ग्रहणमपि न भवति अतः ब्रह्म नोपलभ्यते यन्नोपलभ्यते तन्नास्ति इति व्याप्तिः उक्ता यथा शशविषाणादिकं शशविषाणादिकं नास्ति अत एव नोपलभ्यते एवमेव ब्रह्म नोपलभ्यते अतः नास्ति इति ज्ञायते तस्मात् विशेषतो अग्रहणात् विशेषतया न गृह्यते तत् इति व्याप्त्या ब्रह्मणः नास्तित्वम् अभावरूपत्वम् अथवा ब्रह्मणः अविद्यमानत्वम् असत्त्वं वक्तुं शक्यते इति पूर्वपक्षः तन्निरस्यते तन्न सिद्धान्तेन उच्यते तथा नास्ति कुतः आकाशादिकारणत्वात् ब्रह्मणः अर्थात् आकाशादिकारणत्वं नाम यत् कारणं तदवश्यमेव भवे तदवश्यं भवेदेव यदि नाम कारणत्वं यस्मिन् भवति तदवश्यं सदेव भवति अर्थात् सदेव नाम तदस्ति तद्भवति च यथा मृदादिकं तथा च अविद्यमानस्य कारणत्वं नास्ति अविद्यमानस्य कस्यचन तत्वस्य यस्य कस्यचित् यथा शशशृङ्गादीनां कारणत्वं नास्ति किमपि नोत्पद्यते असतः यत्किञ्चित् उत्पद्यते सतः एव उत्पद्यते अतः किं ज्ञायते आकाशादिकं जायते इति श्रूयते तर्हि जायमानानाम् एतेषाम् आकाशादीनाम् अवश्यमेव किञ्चिदेकं सद्रूपं कारणं स्यात् इति ज्ञायते कुतः

पृथिव्यादीनां भवति आकाशस्य न भवति तर्हि आकाशस्यापि जनिमत्वं वर्तते इति श्रुत्या श्रुतं तस्माद्वा तस्मादात्मना तस्मा आकाशसम्भूतः इति तेन आकाशस्यापि कार्यत्वं वर्तते कार्यत्वमस्ति अत एव तत् सकारणकमस्ति यथा क्षुत्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् तर्हि यत्र तर यत्र कार्यत्वं तत्र तत्र कारणमपि अपेक्षते

कार्यस्य सृष्टिया एव कारणस्य आक्षेपः भवति तथा च आकाशादिः सर्वं कार्यं ब्रह्मणो जातं गृह्यते श्रुत्या गृह्यते यस्माच्च जायते जा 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 किञ्चित् तदस्तीति दृष्टं लोके अर्थात् इदानीं का व्याप्तिरुक्ता

कार्य कारणभूत ब्रह्मण सीकर्तव्यं अतः कारणमेव्याया पूर्वभाव पूर्व तत्व वर्तवते तथा तस्य तस् सूर्वकमेव्य सत् आपाद्यते अतः यस्माच्च जायते किंचितित्ति दृष्टि लोके यथा घटाकुरादी कारण मृद्वी जाति अर्थ कारणस्य पूर्वाभाित्वं पुराभाित्वं नाम वर्था पूरक्षणे वर्तमानत्वं उभयोपि भवति तथा च वर्तमानत्वोपि पे अपेक्षते कार्यापेक्षया ज्येष्ठत्वोपि संभवति कथं उदाल्मचते घटां पुरादि कारणं मृद्वी जाती घटं प्रति मृदुत् अंकुरं प्रति बीजं यथा पूर्वभावी भवति कार्यापेक्षया पूर्वाभावी भवति एतदेव

సమాన సమానం మతం సమ్మతిరస్తి కథం కారణభావాత్ కారణం కిచిద్ భావం భేత్ తర్థ కార్య కార్యోత్పత్తి ప్రాక్షణే కారణస్ సద్భావ అవశ్యమే స్వీకర్తవ్య కారణమే నాస్తి ఉచ్యత కార్య ఉత్ప్యే తం సర్వస్మాత్పేత अभाद भाव यदि उत्प्य है कशय कार तेरे अभाव कचन उत्प्यते यद्यस्मात यहाँ बहुव अभास्स तेभ्य अभाव्यदसंबद्धभा बहव उत्प्यन तथा तथा तो लोके न दृश्यते क्षीरा दध्यर्थी क्षीरमें उपादत्ते क यतः इदानीं दति क्षीररूपेण वर्तते स्वकारणरूपेण वर्तते स्वकारणे वर्तते अतः कारणमेव उपादत्ते यः कार्यमपेक्षते तथा च दद्यर्थी क्षीरमेव उपादत्ते न तु अन्यत उतह कारणभावात् च कारणं किञ्चित् वर्तते तस्य भावरूपं तत् कार्यापेक्षया कार्योत्पत्यपेक्षया पूर्वभावी भवति तेन किं न्यायते ब्रह्मा जग अस्य जगतः कारणम् इति श्रूयमाणम् जगत्सृष्ट्यपेक्षया पूर्वभावि भवेत् अर्थात् पूर्वमेव तस्य सत्त्वं वर्तते इति ज्ञायते अतः ब्रह्मणः ब्रह्मण अस्तित्वं ज्ञायते तस्मात् आकाशादिकारणत्वात् अस्ति तद्ब्रह्मा आकाशादिकारणत्वेनैव हेतोः ब्रह्मणः वर्तमानत्वम् अस्तित्वं सत्त्वं गम्यते අතහා තස්මාත් අස්ති තදබ්‍රම් තාච අතර අනුමානම් කතුම්බවති විමතම් ජගත සද පාදානකම් අතර ජගත විශෂය කළු විචාරහතහ විමතම් ජගත සදපාදානකම් ජගතහ කාරණ නස්තිනවායිතිචේ අස්ති දුශකාරණන නස්ති සදෘපම් කාරනම් වුවත්තදේ ඉති සාධ්‍ය විමතම් ජගත සදුපාදානකම් කතහා හේතු කහ කාරියත්වා හිති හේතු सम्मत सम्मतवत् सम्मतवत् नाम यत्र यत्र कार्यत्वम् उच्यते तत्र सर्वत्रापि इयं व्याप्तिः सम्मता अतः घ यथा घटः यथा पटः इति व्याप्तिः अनन्तरम् अग्रे न च जा असतः जातं किञ्चित् तद् गृह्यते लोके कार्यम् अस न असतः जातं किञ्चित् तद् गृह्यते लोके कार्यं तत्र विपरीतमपि उच्यते ततः कारणात्

Earth... वाद तस्य असत्वादेव वा नोपलभ्येत यदसत् तन्नोपलभ्यते तद्वदिदानीं नामरूपादिका नामरूपादीनां कार्याणाम् असत्कारणकत्वम् इति उच्यते तर्हि निरात्मकत्वं कार्याणामपि स्यात् निरात्मकत्वं यतः स्यात् अत एव तेषां ग्रहणमपि न स्यात् नोपलभ्येत उपलभ्यते तु तो तत्र नोपलभ्येत इति आपत्तिः तो तद्विरुद्ध प्रतिपत्तिरस्त्यत्र लोके किमिति कार्यं किञ्चित् उपलभ्यते अत्र यदि अस्य कार्यस्य उपलभ्यमानस्य प्रत्यक्षादिभिः प्रमाणैः गृह्यमाणस्य अस्य जगतः कारणं यदि असदिति उच्येत तदानीम् अस्य जगतः ग्रहणम् उपलब्धिर्वा न स्यात् तथा तु लोके विपरीतमेव दृश्यते किमिति प्रत्यक्षादिप्रमाणैः अयं प्रपञ्चः गृह्यते तस्मात् किं ज्ञायते तस्मा तो अस्ति ज्ञायते। तथा ब्रह्म अस्तियते असतचे कार्य गृह्यणम असदन्वतमें तत्पिट्रपत्ति प्रदर्श्य असांजस्य प्रदर्श्य यदि असतचे कार्यंगण इन उपलभ्यते पूर्व उपलभ्यते ಘಟಸ್ ಸನ್ ಪಟಸ್ಸನ್ ಸತ್ವಲಭ್ಯತೆ ವರ್ತಮನರ್ಥ ಅಥವಾ ತದ್ದು ಇಂಜಟ ಸನ್ಪಟ ಇನು ಅನುಭೂಯ ಸಾರಗತ ವರ್ತದೆ ಘಟಸ್ ಸನ್ ಘಟಸ ಮೃತ್ ವಿಮೇ ಮೃತ್ಕನುಭೂ ಸ ಕಾರಣ ವಿ

अतः ब्रह्मणः सत्त्वविषये इदानीं संशयः न उचितः तत्र कथम् सज्जायेत इति श्रुत्यन्तरम् असतः सज्जन्म असम्भवम् अन्वाचष्टे न्यायतः तथा च एतात्पर्यन्तम् अस्माभिः किमुक्तं श्रुत्याधारेण अयमर्थः निर्णीतः श्रुतौ ब्रह्मणः जगत्कारणत्वं प्रतिपादितम् किञ्च अनुभवोऽपि अस्माभिः अवलोकितः

അസദൈവ സോമ്യ ഇതീദേവ ദ്യം ഇയാദി പൂർവക്ഷീകൃത്യ തത്ത പരം കഥം ഖലു സോമ്യ ഇയാദി നമ്മ കഥം അസദ് ഭർത്തി പ്രശ്നദ് പൂർവക്ഷകേ ഉച്ച കഥമസത്ത് സജ്ജാത് ശ്രുതിരവ സ്വം പൃച്ഛത് അർത് കഥം ഇതദ് ഭവവിഹത്തിന് അഥവാ അസ്വത്വ ൂപേ അസ്തി ജാനവിഷയം എസ് വർത്തേ

සද බ්‍ර් තියුතන් ්‍රස්මාත්නාම ශද්‍යන්තර බලාාත් රුවෝක්තතරම් අස සජාතයට ශුද්‍යන්තර බලාාතු සදේව බ්‍රහ්හ ඉති ඥායතයේ තද්‍යති බृද්ධීජාධීවත කාරණම්ස්යා අචේතනන්තරහින තාම ඉතරත්වා අග්‍රිම ආශංක අස්තු බ්‍රහ්හා වර්තතය ඉති ඥාත කියේන හේතුනා කාරි ජග කායවයෙන හේතුන

బ్రహ్మణ అది అచేతనం బగ్రిమాశంక తృద్బీజాదివత్ కారణం సత్ అచేతనం తర్హి కారణం తదేతనం ఇది నిరాక్రీయ కామయతృత్వామయతృత్వా బ్రహ్మణ కామయతృత్వం ఇచ్చాకర్తృత్వం జ్ఞాయతే ఇచ్చతి బ్రహ్మ

ఉత్పద్య ఇచ్చాచేత కథం ఎనం అపేక్ష తదే జ్ఞానం చైతన్యమిచ్య్రహ్మ జ్ఞా జ్ఞానూపం బ్రహ్మసర్వ్ఞం ఇది ఉభయత్ర ఉచ్యత ఉభయస్వమితి సర్వ్ఞమితి సర్వయకజ్ఞానవత్ బ్రహ్మ ఇది వక్తుం శక్యే అతవి సంభవతి అతైవ సో కామయత బ్రహ్మణ విద్యమాన బ్రహ్మణ సద్రూప్రమణ అచేతనం నిరాకృతం కామైత్రేతుమయతే తచ్చేతనం అత కృత్వత్తి తర్నీ త్ఞానూపరి సంభవతి జ్ఞానంతు అచేతన జడ విరోధీ వర్తె జ్ఞాన రూపం జనరుపంచే బ్రహ్మ తస్ ఇాకర్తృత్వం నంభవతి కామయతృత్వాత్ అస్వదాదివత్ అనాప్తకామంచేది ఇత ఇ పరం ప్రశ్న అస్త్ బ్రహ్మణ కామయతృత్వం ఏత్య ఆప్తకామత్వ సిధ్యతి ప్రశ్న ఆప్తకామత్వ బ్రహ్మ పూర్ణం పూర్ణంచేద్ బ్రహ్మ ఆప్తకామ ఆప్తకామం త

पितृस्वारस्यम अग्रं कृक्षायम पश्यामा ओम सहना भवतो सहनो भवतो साहवीरं क्रवावहि तेजस्विनावधी तमस्तमा विद्दुशावहि ओम शांत शांत शांती संदेहा संतिवा नमो नमो देह जगत् मिथ्या इति वदन्ति न यदि कार्य मिथ्यास्य चेत् ब्रह्मपि मिथ्या भवेत न

यदि का कार्यमेव मिथ्या भवति चेत् तस्मात् कारणात कारणं मिथ्या भवितुमार्हति हो वा आ, लोके तथा गृह्येत वस्तु तस्तु ब्रह्मविषये तु एवं नास्ति इति श्रुतिः वदतु ब्रह्मणि बाधो वर्तते अस्याः व्याप्ते अन्यत्र अन्य व्यभिचारो वर्तते ब्रह्मणि अन्यत्र सर्वत्र गृहीतुं शक्यते तत्रापि कारणमेवमस्ति

तत्र तत्र कारणीभूता ये वर्तन्ते तेष्वपि तादृश धर्मो वर्तते अतः सर्वस्मिन् जगति मिथ्यात्मस्ति इत्युक्ते तादृश धर्मः ब्रह्म तत् कारणीभूत ब्रह्मणि अपि स्यात् इति भवतां प्रश्नस्य विस्तारः एवं कर्तुं शक्यः मया किञ्चित् विस्तारः कृतः तत्र का उत्तरं तु एवमस्ति ब्रह्मणः नाम का जगतः कारणमित्युक्ते मिथ्यात्वमिति यः धर्मः वर्तते

ब्रह्म सर्व प्रति कारण न क्या कार्य धन्यवाद अस्त तो तरी तो प्रश्न सी वो चे स्वामीनाथ धन्यवाद च धर्मस्य सर्वधर्मस्वरूपणे अवतारवरिष्ठाय रामकृष्णायते नमः रामकृष्णायते नमः